शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुभमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावत् भाति साक्षात् कुरु पवनपुरे अन्धभाग्यञ्जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यतन्यत् तन्वा वाचा धिया वा भजति पदजनः शुद्रतैव स्फुटेयम्। एते तावत् वयन्तु स्थिरतरमनसा विश्वपीठापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्यत्पराभ्याम् अपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छत्वादतश्चादितपरसुखचिद्गर्भ निर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते। निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलि सुभगतमे निर्मलब्रह्मसिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्। निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोधेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले। तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठवैकुण्ठरूपं। तत्ते प्रत्यग्रधाराधर ललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम्। लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्तसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुताघारनाथ। कष्टाते सृष्टिचेष्टा बहुतर भवकेतावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने। नो चेज्जीवा कतौ वा मधुरतरमिदं त्वत्वपुच्चित्रसार्द्रं नेत्रैशोद्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन्। नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्तान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च। इत्तन्निःशेषलभ्यो निरवधिकफलः
पारिजातो हरे त्वं क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्धिव्रजोऽयं कारुण्यात् काममन्यन् तदति खलु परे स्वात्मतत्त्वौ विशेषात् ऐश्वर्याधीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्पीतभाग्याः त्वञ्चात्मा रामये वेद् यदुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृकैश्चोभगीतम् अङ्का सता श्रीरखिलवितसि न क्वापि ते सङ्गवार्ता तत्त्वाधागारवासिन्न मुरकर भगवत् शब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्तिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमात्रहसितोल्लासं सुनासापुटम् घण्टोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौ वनमाल्यहारपटलश्रीवत्सदीप्रं भजे केयूराङ्कतकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्भाकुचतुष्कशङ्कतगता शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योतरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकम् पुष्णाति विष्णो विभो तत्तादृक्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्याभदकष्टमच्युत विभो त्वद्रूपमानोज्ञः प्रेमस्थैर्यमयात च फलफलाच्चाबल्यवार्तोऽधभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्तिरेत्यस्मिन्नन्यदभिप्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्ताधरा एवं भूतमनोजदानवसुधा निष्यन्तसन्तोहनम् त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वताम् सत्यप्रेरयते मतिं मतयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यभिषीदबाष्पविसरैरानन्दमोक्षोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयाद्भृशो तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभा निष्कामन्नियतस्त्वधर्मचरणं यत्कर्मयोगाभिधम् तत्तुरेत्यफलै यतौ उपनिषदज्ञानोपलभ्यं पुनः
तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मः भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याश्चर्यनिर्यन्मलाः बोधे भक्तिपथे तवाप्युचिततामायान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथा रसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सत्यसिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रता द्रुततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमथभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममोन अहन्धन्यान्मन्ये समधिगत सर्वाभिलषितान् गतक्लिष्टं कष्टं तव चरणसेवारसफरेऽप्यनासक्तं चित्तं भवति पदविष्णो कुरु दयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहङ्गायं गुहजनविवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौखप्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्महृदयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीशस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतं प्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम शैव प्रचमये अशेषक्लेशौखन्न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैकमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवन् भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेदखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान्मे कुरु शरणयुग्मन् धृतरसं भवत्क्षेत्रप्राप्तो करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिव्याधिप्रसभचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यदा विस्मर्यासं दुरुपशमपीडापरिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः
भवत्स्नेही सोऽहं सुबहुपरितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगदभारं प्रशमयन् भवद्भक्तो तं झटिति कुरु मां कंसदमन किमुक्तै भूयोऽभिस्तव हि करुणा यावदुदीयादगन् तावद्देव विविधार्थप्रलपितः पुरः क्लिप्ते पादे वरद तव नेष्यामि दिवसान् यथाशक्ति व्यक्तन् नतिनुति निषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावतीं कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढधादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्दरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषया तथा बहृत्या स्महे भवतुपासनोन्मुखाः अस्फुटेव भूषिते प्रयत्नदः धारये मधिषणा मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् ऊर्ध्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वताश्रयाः ध्यायतां सकलमूर्तिमीदृशिम् उन्मिषन्मथुरता हृतात्मनाम् सान्द्रमोदरसरूपमान्दरं ब्रह्मरूपमयि तेव भासते तत्समास्वतनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखन् कल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुगनारतादिवत् त्वत्समाधिविजये तु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजशुषुं नयाशनैः लिङ्गदेहमपि सन्त्यजन्नथ कलीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षकैरुत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ मकरालये यदा शेषवक्त्रदगनोष्मणाद्यते ईयते भवदुपाश्रयस्तथा वेधसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलययेदि मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभित्य जगदण्डमोजसा तस्य चक्षिति पयो महो निलद्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशि व्रजन् विच्युतिं न भजते जगत्पते
सच्चिदात्मक भवद्गुणोदयानुच्चरन्दमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम्। नो मृत्युश्च तथामृतं च समभून् नान्नोन्न रात्रिस्थितिः तत्रैकस्त्वमशिष्यथा किल परानन्तप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तथा निर्लीनताम् आययुः तेषान्नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्थकालविगता वीक्षांसि सृक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विततुस्तस्या सहायक्रियाम् मायासन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मको बीजमहान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत्त्वं महान् खल्वसौ सम्पृष्टं त्रिगुणैस्तमोति बहुलौ विष्णो भवेत् प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसा विधिभवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वादार्कपाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विदुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्वद्फलात् शब्दाद्यो मदतः ससर्जित विभो स्पर्शन् ततो मारुतम् तस्मात् रूपमतो महो धजरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलनादाद्याध्यधर्मान्वितं बोधग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जातः पृथक् नो शेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तथा त्वन्नानाविधसूक्तिभिर्नुदगुणस्तत्त्वान्यमून्या विशन् चेष्टान् शक्तिमुदीर्य निघटयन् हैरण्यमण्डौ व्यथाः अण्डन् तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्तन्न कृताश्च दुर्दश जगद्रूपौ विराटाह्वयम्
साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् इति श्रीमन्नारायणीये विराट्पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षष्ठं दशकं विराट्देहस्य जगदात्मत्ववर्णनम्। एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वतन्ति पादोध्वक्तेशमभिदेव रसातल तलन्ते कुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं जजानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलञ्जघनमम्बरमङ्गनाभिः वक्षश्च चक्रनिलयस्तव चक्रपाणे ग्रीवामघस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरभ्यन्नैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्थ छन्दांसि केशवघना तव केशपाशाः उल्लासि चिल्लियुगलं दृगिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेषविश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽश्वियुगलं तव नासिके द्वे लोभत्रपे च भगवन्नथरोत्तरोष्टौ तारागणश्च दशनाशमनश्च दंष्ट्रा मायाविलासहसितं स्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयः स्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देव मनः सुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः श्रोणीस्थलं मृगगणाः पतयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहू चारूरुयुग्मचरण करुणाम्बुधे ते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्थिकुलानि शैलाः नाट्यः सरित्समुदयस्तरवश्च रोम जीयादितौ वपुरनिर्वचनीयमीश ईदृग्जगन्मयवपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिपनमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देवचतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकम् यो भूत्स्फीतरजो विकारविकसन्नानासि सृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं कल्पनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावत् त्वं जगतां पते
तपेत् एवं हि वैगायसीन् वाणी मे नमशिश्रवश्रुतिसुखां कुर्वंस्तव प्रेरणात् कोऽसौ मामवदत् पुमानिधि जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनेक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमाथ तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विगृते भाते जगत्यो बहिः शोकक्रोधविमोहसाध्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिप्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणि श्यामावता तद्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथावितोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्तसर्वशमलौ वैकुण्ठरूपं च ये नानादिव्यवधूजनैरभिवृता विद्युल्लतातुल्यया विश्वोन्मादनहृत्यगात्रलतया विद्योतिदाशान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयं यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पदी प्राकृति श्रीवत्साङ्कितमातकौस्तुभमणिच्छायारुणङ्कारणं विश्वेशान्तव रूपमैक्षतविधिस्तत्ते विभो भातु मे कालाम्भोदगलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमुदारमन्दहसि दस्यन्तप्रसन्नाननम् राजत्कम्बुगधारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुतुष्टिकरौ वपुस्तव विभो मद्रोहमुद्वासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूत् त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् नाना जानस्येव मनीषितं मम विभो ज्ञानं तथा पातय द्वैताद्वैतभवत्स्वरूप परमित् आचिष्टतन् त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते बविधान सर्गविधिभिर्बन्धोऽपि सञ्चायते इत्याभाष्य गिरं प्रतोष्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयस्य भगवन्नुल्लासयोल्लागताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेतान् सृष्टिं चक्रे पूर्वकल्पो विमानां सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिदाश्च रजनी बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम्
अस्मादृशां पुनरकर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तथापि सृष्टिः पञ्चाशतप्तमधुना स्ववयोऽर्थरूपम् एकं परार्थमधिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जठरं समीयुः तदेतमेकान्नवमासविश्वं तवैव वेशे पणिराजिशेषे जलैकशेषे भुवने श्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिल जीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात् मदया निजान्तस्थितेषु विश्वेषु तथातदृष्टिं ततस्त्वदीया दयिनाभिरन्ध्रातु तञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमालां संक्षेपरूपं मुकुलायमानं तदेतदम्पोरुहकुट्मलन्ते कलेबरातो यपते प्ररूढम् बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्दत सम्पुल्लपत्रे नितराविचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थौ उत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्ति वातालय वास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायण अखिलगुरो भगवन्नमस्ते नारायण अखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवत् अवहिनाभिपङ्केरुहे उदस्विदितमम्बुधा उदितमित्यनालोकयन् ततीक्ष्णकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजं महार्णवविकूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष विमलोधरे क एष कमलोधरे मगति निस्सहायो ह्यहं कुतस्विदितमम्बुजं समजनीति चिन्तामगात् अमुक्ष्य हि सरोरुह किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढतीः त्वदीयमतिमोहनन् न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गको मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रतीः समाधिबलमातते भवदनुग्रहेकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत्
प्रभोत विशदीकृतः सकलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमुकुटोल्लसत्कटकहारकेयूरयुं मणिस्फुरितमेकलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्ततै भावये कमलजन्मनि दर्शितं श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दृष्ट्या दृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मटाम् इति द्रुहिणवर्णितः स्वगुणपं हि मा पाहि माम् लभस्व भुवनत्रयी रचनदक्षतामक्षताम् गृगाणमदनुग्रहं कुरु तपश्च भूयो विधे भवद्वखिलसाधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमा तथा मुदितचेतसा पेतसं शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोफलं मतिबलं च पूर्वाधिकम् उदीक्ष्यखिलकम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितौ पवनपातसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रभवृतो प्रजानिर्मितौ तथाविधकृपाभरो कुरु मरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुतयोक्षितैरीक्षितैः अत इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितफलोथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि तदा तिरश्चां जातिं मनुष्यनिवहानभिदेवभेदान् मिथ्याग्रहास्मि मदिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चवितां ससृष्ट्वा उद्दामतामसपदार्थविधानतो नः येने त्वदीयशरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवतेकदेशः नामानि मे कुरु पदानि जहाविरिञ्चेत् यादौ रुरोध किल तेन स रुद्रनामा एकादशाग्भयतया च विभिन्नरूपं रुद्रौ विधाय दयितावनिताश्च दत्त्वा तावान्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टिभयदा कृतिरुद्रसङ्गः सम्पूर्यमाण भुवनत्रयभीतचेताः मा प्रजासृजतपश्चरमङ्गलायेत्याचष्टतं कमलभू भवतीरितात्मा तस्यादसर्गरसिकस्य मरीचिरद्रिः तत्राङ्गिराः क्रतुमुनिः पुलकः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवन्
भवतङ्घ्रितासः धर्माधिकान्नभिसृजन् न थ कर्तमञ्च वाणी विधाय वितिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विरराम तमो विमुञ्चन् वेदान् पुराणनिवगानपि सर्वविद्याः कुर्वन्निजाननगणा चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्याजमानुषकुलानि विवर्त्ययं स्वं गोविन्दमारुद पुरेश निरुन्तिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अत एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनगातयस्ते भवद्विलोकाय विकुण्ठलोकं प्रभेदिरे मारुतमन्दिरेश मनोजनैः श्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनूपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनं विवुक्षून् त्वास्तौ जयस्तान् विजयोऽप्यरुन्ताम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान्ते त्यगतिं भजेतम् इति प्रशब्दौ भवताश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गिर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावत पार्षदौ तौ सम्भ्रम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपन्यगातीः त्वदीयभृत्यावत काशपातौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नादमशेषलोकम् वृषान्यरुन्धान् निजवासनान्तौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य चचार गर्वाद्विनतन् गतावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयं स्वां भक्तैकदृश्यः स कृपानिते त्वं निरुन्दिरोगान् मरुतालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ
द्वादशं दशकं वराहावतारवर्णनं भूमियुद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभुः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यबिबं पुरस्तात् अत्याभिमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणै यतोऽस्य नासापुडात् समभवः शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भतास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता वितिरगात् सगसूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजिदस्य माया इत्यौ विचिन्तयति धातरिशैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणज्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविदूतरोमा प्रोक्षिप्तवालधिरवाङ्मुखघोरघोणग तूर्णप्रतीर्णजलतः परिघूर्णदक्ष्णा स्तोत्रेन्मुनीन् शिशिरयन्नवतीरितस्त्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्यमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमतीमगवेशयस्त्वाम् यक्स्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संसेवितो संवेशिताञ्छटिति कूटकिटिर्विभो त्वम् आपादुकान् विगणय्य सुरारिखेडान् दंष्ट्राङ्कुरेण वसुधामदता सलीलम् अभ्युत्तरन्नथरान् नशनाग्रलग्नमुस्ताङ्कुराङ्कित इव दिगपीवरात्मा उद्धूतघोरसलिला जलतिरुदञ्चन् क्रीडावराग वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूमि उद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवतवर्णनम् हिरण्याक्षं तावत् भरतभवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमभिनिन्दं स्तव फलं समायावी विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगतितः न तन्क्वासौ क्वासा विधिसमुनिना दर्शितपतः भवन्तं सम्प्राप्तस्तरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तन् दितिसुतमवज्ञाय भगवन्
महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाथाय प्रसवमुदयं तामृतवितौ गतापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगतः नियुद्धेन क्रीडन् खटगडरोद्घुष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्ख्ये द्रुतममुं निरुन्त्यास्सन्त्यातः प्रथममिति धात्रा जगतिशे गतोन्मर्दे तस्मिन् तव खलु गता यान्दिति भुवः गदाघातात् भूमौ झटिति पतिता यामहह भोः मृदुस्मेरास्यस्त्वन् धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि चिन्तत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुतं स्वां समतनोत् गलन् माये माया त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विदधघनरोषान्तमनसं गरिष्ठाभिर्मुष्टिप्रकृतिभिरभिघ्नन्तमसुरं स्वपाताङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयन् तव चरणपादप्रमथितः गलत्रक्तो वक्त्रा दबददृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमथपरविद्योतिहृतयाः मुनीन्द्रासान्द्राभिः स्तुतिभिरनुवन्नत्वरधनुं त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतं चतुर्होतारोग्रौ श्रुगभिवदने चोदरयिडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च शमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसतः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मथुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्दशं दशकम् अभिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्दरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय समये खलु तत्र कर्धमाज्ञः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यम् भगवंस्तामयुधं समासिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या च सुतया च देवहूत्या
भवतीरिदनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया ददौ प्रसादम् स पुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपतेषु देवहूत्या शतवर्षमदव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुको न्यवात्सीत् भर्तृगिरा भवन्निषेवा निरतायामत देवदेवहूत्याम् कपिलस्त्वमजायथा जनानां प्रतयिष्यन् परमात्मतत्त्वविद्याम् वनमेयुषि कर्दमे प्रसन्ने मदसर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गतौगात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चदशं दशकं कपिलोपदेशः मतिरिह गुणसक्ता पन्तकृत्तेष्वसक्ता त्वमृतकृतुपरुन्ते भक्तियोगस्तु शक्तिम् महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिमगतहङ्काराश्च मात्राश्च भूतान्यभिकृतविदसाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपातो रासनाद्यैर्मदङ्गं गरुडसमतिरूढं दिव्यभूषायुताङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिधोघप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनामय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवति जठरखिन्नो जातबोधोऽप्यखाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरभिपदमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहितमकामं कर्मदूतक्पथार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य
त्वङ्गदो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्याम् परमकिमुबहूत्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्वितूयामयान्मे कुरु पवनपुरेश त्वय्युपाधत्स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायण अखिलगुरो भगवन्नमस्ते। अथ षोडशं दशकं नरनारायणावतारवर्णनम् दक्षयागवर्णनं च। दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिक षोडशचापकन्याः धर्मे त्रयोदश दतौ पितृषु स्वताञ्च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसखं महितानुभावम् यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्गडममुन्यगतां सलीलम् अन्वाचरन्नुपदिशन्नभिमोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममध्यवासी वात्सीः चक्रोधतेशमतपोफलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारं कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगते मृदुहा सभाजा प्रीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसन् द्विगजुषद्वमिति ब्रुवाणः त्वौ विस्मयेन परितस्तुवतामदैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनाथयस्ते त्वद्भासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जगृहुस्त्रभयैव सर्वस्पर्वासि गर्व शमनीन् पुनरुर्वशीन्ताम् दृष्टोर्वशीन् तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन् महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वद्वोधिको वरदकृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोऽन्तः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत् तनुमेव शर्वं यज्ञे च वैरपिशुने श्वशुताव्यमानीत् क्रुद्धेशमर्दितमगः स तु कृत्तशीर्षः देवप्रसादितहरा ददलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।
अथ सप्तदशं दशकं ध्रुवचरितवर्णनम्। उत्तानपात नृपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा। अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगतिः शरणं गताभूत्। अङ्गेऽपि दुःसुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोऽधिरोक्ष्यन्। आचिक्षिभे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवत् विमुखैरसूया। त्वन्मोहिते पितरि पश्यति तारवश्ये दूरं दुरुक्तिनिगतः स गतो निजाम्बां। सापि स्वकर्मगतिसन्धरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस। आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः स्वामारराथ तपसा मधुकाननान्ते। ताते विषण्णहृतये नगरीं गदेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ पालस्त्वदर्पितमनाक्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान्। तावत् तपोफलनिरुच्छ्वसिते दिगन्ते देवार्तितस्त्वमुदयत् करुणार्द्रचेताः त्वत्रूपचित्रसनिलीनमदेः पुरस्तात् आविर्बभूवित विभो गरुडाधिरूढः। त्वद्दर्शनप्रमथभारतरङ्गितं दृग्भ्यान्निमग्नमिव रूप रसायने ते तुष्टूषमाणमवगम्य कपोलदेशे संपृष्टवानसिधरेण तथाधरेण। तावत् बिबोध विमलं प्रणुवन्दमेनम् आभाषतास्त्वमवगम्य तदीयभावं राजञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम्। इत्युचिषि त्वयि गते नृपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः। प्रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराजभारः। यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुत्या शान्त्या प्रसन्नहृदया धनदादुपेतात् त्वद्भक्तिमेव सुदृढा मवृणोन्महात्मा। अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन् ध्रुवपते मुदितोऽयमास्ते। एवं स्वभृत्य जनपालनलोलधीस्त्वं वादालयाधिपनिरुन्दिममामयोगान्। इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टादशं दशकं ऋतुचरितवर्णनम्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सवेन नाम। तद्दोषौ व्यतीतमतिः स राजवर्यः त्वत्पादे निहितमनावनङ्गतोऽभूत्। पापोऽपि क्षितितलपालनाय वेनः पौराद्यैरुपनिहितः कठोरवीर्यः। सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत्। सम्प्राप्ते हितकथनाय तापसौखे
मत्तोऽन्यो भुवनपतिर्न कश्चनीति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते ततङ्के त्यक्ताखे परिमथिता ददोरुदण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विज्ञातः पितुरिति तापसोपदिष्टैः सूताद्यै परिणुतभावि भूरिवीर्यः येनात्याकबलितसम्पदन् हरिद्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीनभिलषितानि यानि तानि स्वच्छन्दं सुरभितनो मधुदुहस्त्वम् आत्मानं यजति मखैस्त्वयित्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्यनीचवेषः कृत्वाश्वन्तवतनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ मुनिवरमण्डजेजुषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षता स्वयं स्वम् तद्धत्तौ परमुपलभ्य भक्तिमेकां गङ्गां ते विहितपदः कदाभिदेव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानन् सनकमुखोदिदन्तदानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक्पृथुवपुरीश सद्वरं मे रोगौघं प्रशमय वातके गवासीन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनविंशं दशकं प्राचेतसकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतद्रुतो प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाकुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममीद्य तत्तटे सरोवरं सन्तदृशुर्मनोहरं तथा भवत्तीर्थमिदं समागतः भवो सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उभादिशद्भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममी जलान्तरे भवन्दमासे विशतायुतं समाह भवत्सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न तपोभिरेषामतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारतप्रदर्शितात्मा भवदात्मताययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पदगेन्द्रवाहनः
विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितद्युतिः प्रचेदसान्तावदया च तामपि त्वमेव कारुण्यभरात् परानताः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुदिश्च कामता अवाप्य कान्तान्तनयां महीरुहां तया रमद्वन्दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणा च मां प्रयास्यतेति न्यगतो मुदैव तान् ततश्च ते भूतलरोधिनस्तरून् कृता दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तान्तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेदसो नारदलब्धया धिया अवापुरानन्दपदं तथावितः त्वमीशवादालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ 20तमं दशकं ऋषभयोगीश्वरचरितवर्णनम् प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेयराजादुदितो हि नाभिः त्वां दृष्टवानिष्टतमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्ध्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोधता बर्हिषि विश्वमूर्ते नाभिप्रियायामथ मेरुदेव्यां त्वमंशदो भूरिषभाभिधानः अलोकसामान्यगुणप्रभावप्रभाविदाशेष जनप्रमोदः त्वयि त्रिलोकी भृतिराजभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पतन्ते इन्द्रस्त्वदुत्कर्षकृतादमर्षाद्ववर्षनास्मिन् न जनाभवर्षे यथा तथा त्वन्निजयोगशक्त्या स्ववर्षमेनद्व्यततासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्ती मतोद्वगन्नात्मरताशयोऽपि अजीजनस्तत्र शतन्तनूजान्येषां क्षितीशो भरतोऽग्रजन्मा न वा भवन् योगिवरान् न वान्ये त्वपालयन् भारतवर्षखण्डान् सैका त्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अथ जडोन्मत्तपिशाचचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः शयूव्रतङ्गो मृगकाकचर्यां चिरञ्चरन्नाप्यपरं स्वरूपम् दवाहृताङ्कः कुटकाचले त्वं तापान् ममापाकुरुवादनाथ इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम 20तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ 21तमं दशकं जम्बूद्वीपादिषु भगवदुपासनाप्रकारवर्णनम्
मध्योद्भवे भुवैलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी शर्वेण मन्द्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमतीश्वर संश्रये त्वां भद्राश्वनामक इलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानम् कल्पादगूढनिगमोद्धरणप्रवीणं ध्यायामि देवहयशीर्षतनुं भवन्तम् ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमाणम् उत्तुङ्गशान्तधवलाकृतिमेघशुद्धज्ञानप्रदन्नरहरिं भगवन् भवन्तम् वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम् लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमाणम् तस्याः प्रियाय धृतकामतनुं भजे त्वाम् रम्ये हृदीचि खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमाणम् भक्तैकवत्सलममत्सरहृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम् वर्षं हिरण्मयसमाह्वय मौतराहम् आसीनमद्रिधृतकर्मठ कामठाङ्गम् संसेवितोऽपि दृगणप्रवरोर्यमायन् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महितमन्त्रनुदिप्रभेदैः दंष्ट्राग्रघृष्टघनपृष्ठघरिष्ठवर्ष्मा त्वं पाहि विज्ञनुदयज्ञवरागमूर्ते यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुतरूपशाली रामात्मकः परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुपास्यमानः आकल्पकालमिह साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेर्करूपमहिषाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपम् क्रौञ्चेम्बुरूपमथ वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वै ध्रुवादिभिरुडुप्रकरैर्ग्रहैश्च उच्छादिकेष्ववयवेष्वपि कल्प्यमानैः त्वं शिंशुमारवपुषामगतामुपास्यः सन्ध्यासुरुन्ति नरकं मम सिन्धुशायिन् पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षम् नीलाम्बरन्धृतकलं भुजगाङ्गनाभिः जुष्टं भजे हरगदान् गुरुगेहनाथ इति श्रीमन्नारायणीये जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनं नाम एकविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम् अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमे गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलाङ्कुलटां मताकुलाम् स्वतः प्रशान्तोऽपि तथा हृदाशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षयन् प्रिया पुरामनाक्त्वत्स्मृतिवासना बलात् जुहावनारायणनामकं सुतम् दुराशयस्यापि तथा त्वनर्गतत्वदीयनामाक्षरमात्रवैभवात्
पुरोभिपेदुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चतीत्यारुरुधुर्बलादमे निवारितास्ते च भवज्जनैस्तथा तदीयपापन्निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः विदिता भवादृशामिति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां व्रता तयः पुनन्ति पापन्न लुनन्ति वासना अनन्तसेवा तु निकृन्तिति द्वयीमिति प्रभो त्वत्पुरुषा बभाषिरे अनेन भो जन्मसहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यतौषधं गतान् इति प्रभो त्वत्पुरुषा बभाषिरे इति ऋतैर्याम्यभटैरपाश्रिते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षतुच्छकैः स ते भवादालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतूपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनौ व्यथितसर्गविवृद्धिकामः आविर्बभूवि तथा लसदष्टबाहुः तस्मै वरं दधितताञ्च वधूमसिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्त्वृषिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरततस्य स विश्वरूपः त्वत्स्तोत्रवर्णितमजापयदिन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्गैरमुह्यदवशस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजद्भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुति सिद्धगुणावृतेन प्रादुर्भवन्न चिरतो नुदिभिः प्रसन्नः
दत्त्वात्मतत्त्वमनुगृह्य तिरोधथाथ त्वद्भक्तमौलिरतसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्कापयन् गुणगणन् तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अद्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्यमहत् समाजे निःशङ्कमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिशेषे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरभिभ्रममपास्य गतः पतन्ते त्वत्सेवनेन धितिरिन्द्रवधोऽध्यथापि तान् प्रत्युतेन्द्र सुकृतो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश इति श्रीमन्नारायणीये दक्षचरितं चित्रकेतूपाख्यानं चेति त्रयोविंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते